महागणपति हवनाक्षं करिष्ये ओम कविं हवामहे कविं कवीनां स्वाहा ओम गणानान्दवागणपति तुम सच्चिदानंदानि होसि तुम प्रत्यक्षं ब्रह्मासि पुण्यामयाज्ञानमया स्वाहा सर्वं दिग्गजं तत्त्वो जायते सर्वं दिग्गजं तत्त्वस्तिष्ठति सर्वं दिग्गजं विजयमयश्री सर्वं दिग्गजं विजयकृत्यति त्वं भूमिलाभो नलो नमः स्वाहा पंचत्वारि वाक्पदानि त्वं गुणत्रया देवः त्वं देहत्रया देवः त्वं कालत्रया देवः त्वं मूलाधारे स्थितो जनिजं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं स्वाहा ओम ब्रह्मात्मं विष्णुत्वं रुद्रत्वं विष्णुत्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवस्वरं स्वाहा गणादीन् पूर्वोच्चार्य गणादीन् तदनन्तरं मनस्वारं परतरः खेन्ददशतं दारे मध्यम एतत्त्वमनस्वरूपं विकारं पूर्वरूपं प्रकारं मध्यमरूपं मनस्वाष्टान्तरूपं बिन्दुरुत्तररूपं नादसन्धानं संभिदा सन्धिः प्रियः गणेशी विद्यागणकर्षी गायत्री छन्दः श्रीमहागणपतिदेवता ॐ गणपतये नमः स्वाहा एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति ओम बीजापूर्वदेक्षकारुक्लशचक्रां च पाशोत्फला दीक्षग्रस्विषारत्नग्रशत्रिविद्यां भूरुहः ध्येयो वल्लभया धूर्मग्रया सुस्तोद्भूषया विश्वोत्पत्तिविपत्तिसंस्थितग्राविशेषार्थः कुलं पृथ्वीपात्रे लक्ष्मीगणपते नमः गन्धर्वगणपते नमः स्वाहा आगाधपात्रे नमः स्वाहा किं वायुपात्रे नमः स्वाहा किं तेजपात्रे नमः स्वाहा इमं यजमानं नानागोत्रोद्भवानां नानानामधेयानां यजमानः सह कुटुम्बानाम् अनुकूलं प्रयच्छा प्रतिकूलं नाशया आपदो निवारय निवारया सुखदो वर्धया स्वाहा ओम श्रीं ह्रीं क्लीं सौः सुन्दरमोषवाय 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 स्वाहा ब्रह्मण्याय नमः ओम श्रीरुद्राध्याय कृष्णमहामन्त्रस्यापूर्वक्षीणस्तुतः संग्रहमूर्तिस्वरूपो योधावादित्यप्रमपुरुषस्य श्रुत्रो देवता अग्निकृतजन्माष्टकायागः श्रीरुद्राध्याय श्रीरुद्रो देवता एका गायत्री छन्दः परमेश्वर ऋषि श्री सांपदाश्री रुद्रहवणे विनियोगः ओम नमस्ते जातिहोत्रात्मय कंठे कालाक्तवृत्ताक्षलकृतजलाक्षन्दकोदण्डहस्ताः दक्षिया अर्द्राक्षमाला सुललितवंशशाम्भवामूर्तिभेदाः रुद्रा श्रीरुद्रसूक्तप्रगतविभवान् प्रियश्चन्द्रलोक्यो ओम दन्तमे मयश्चमे प्रियन्तमे कामश्चमे कामश्चमे सोमनसश्चमे भद्रञ्चमे श्रेयश्चमे वस्यश्चमे सश्चमे भगश्चमे सुमनञ्चमे अन्ताचमे धृताचमे क्षेमश्चमे धृतश्चमे विष्णुञ्चमे महश्चमे धृतश्चमे गात्रञ्चमे सुमश्चमे भूतश्चमे श्रीरञ्चमे रयश्चमे रञ्चमे वरञ्चमे अक्षञ्चमे नामेश्चमे जीवाश्चमे दीर्घाय स्वञ्चमे अनमित्रञ्चमे भेञ्चमे सुगञ्चमे सेनञ्चमे सुषाचमे सुदरञ्चमे ओम शान्तिः तं पृथ्वीतत्त्वात्मने श्रेयामः स्वाहा तं सर्वतत्त्वात्मने दामोदार सर्वपदार्थजां स्वाहा गुरुब्रह्मा गुरुविष्णु गुरुदेवो महेश्वरः गुरुसाक्षात् गुरुब्रह्मा तस्मै श्रीगुरवे नमः ओम नमो भगवते रुद्राय ओम नमस्ते नमस्ते तस्मैवाभ्यां स्वाहा यादेशश्रुतवासनं बभवदेधिनः शिवादत्यायादयानन्दमय स्वाहा याते रुद्रशिवाधनुर्घोरामावकाशनीतयानस्त्रवादिन्द्रमयाग्रहण्डाभिराजि स्वाहा यामहिङ्ग्रहण्डहस्तैव पुनश्चस्वेशवाङ्ग्रहृदान्तर्माहिं जयपुण्डित स्वाहा शिवीनमृदा पादरसाक्षाभामदीर्घास्त्रवञ्जग्रहण्डास स्वाहा अभ्यवोतदधिवक्ता विष्णुः स्वाहा ओम नमो हं यवाहवेदे नान्यध्यानतये स्वाहा उमाक्षेभ्यः पुष्पणामतये स्वाहा नमस्तस्मिञ्जराय कृषिवृद्धेनामतये स्वाहा नमो भुवनाय व्याधिनेनामतये स्वाहा नमो हरिकेशाय विजयष्टानामतये स्वाहा नमो पुरस्य हेचैकदामतये स्वाहा नमो रुद्राय राविणे क्षेत्राणामतये नमः सभाभ्यः सभापतिभ्यश्च वो नमः स्वाहा नमः श्वेभ्यः स्वपतिभ्यश्च वो नमः स्वाहा
नमाभ्याघ्नीभ्यो विध्यं देभ्यश्च वो नमः स्वाहा नमो गुणाभ्यस्त्रिं हरेभ्यश्च वो नमः स्वाहा नमो वत्सेभ्यः वत्समनेभ्यश्च वो नमः स्वाहा नमो प्राणेभ्यो प्राणेभ्यश्च वो नमः स्वाहा नमो गणेभ्यो गणेभ्यश्च वो नमः स्वाहा नमो रूपेभ्यो रूपेभ्यश्च वो नमः स्वाहा नमो महद्भ्यः क्षुद्रेभ्यश्च वो नमः स्वाहा नमो भ्यः वो नमः स्वाहा नमो देभ्यो देभ्यश्च वो नमः स्वाहा नमो सेनाभ्यश्च वो नमः स्वाहा नमः क्षत्रेभ्यः संग्रहीतेभ्यश्च वो नमः स्वाहा नमस्तक्षभ्यो रथकारेभ्यश्च वो नमः स्वाहा नमः पुराणेभ्यः कर्णारेभ्यश्च वो नमः स्वाहा नमः पुण्यष्टेभ्यो राजेभ्यश्च वो नमः स्वाहा नमः ईशकृभ्यश्च वो नमः स्वाहा नमः वैभ्यश्च वो नमः स्वाहा नमः श्वभ्यश्च वो नमः स्वाहा नमः भवाय रुद्राय च स्वाहा नमः शर्वाय च मंडलाय च स्वाहा नमो नीलग्रीवाय च सिंहाय च स्वाहा नमः कवड्डिने च भक्तिदेहाय च स्वाहा नमः सहस्राक्षाय च निधन्मये च स्वाहा नमः गृहाय च विविष्ठाय च स्वाहा नमः निष्ठमाय च केशवदे च स्वाहा नमः कृष्णाय च वाहनाय च स्वाहा नमः प्रभीसे च स्वाहा नमः कृष्णाय च स्वाहा नमः प्रियाय च स्वाहा नमः सर्वराजाय च स्वाहा नमः शीघ्राय च स्वाहा नमः पूर्ण्याय च स्वाहा नमः श्रोतस्याय च दीप्याय च स्वाहा नमः ज्येष्ठाय च गणेशाय च स्वाहा नमः पूर्णजाय च मजाय च स्वाहा नमः शिवाय च अवरुद्धाय च स्वाहा नमः पुण्याय च बुद्धियाय च स्वाहा नमः सोऽभ्याय च प्रदुसत्याय च स्वाहा नमो याम्याय च क्षेम्याय च स्वाहा नमो द्रव्याय च क्रियाय च स्वाहा नमः श्लोक्याय च रामसान्याय च स्वाहा नमो वन्याय च कृष्याय च स्वाहा नमः श्रवाय च प्रश्रवाय च नमः दुर्गाय च हन्याय च स्वाहा नमः विष्णवे च प्रधाय च स्वाहा नमः भूताय च प्रहिताय च स्वाहा नमः शङ्गिने च शधमले च स्वाहा नमस्ते निर्भवेताय धने च स्वाहा नमः स्वायुधाय च धन्मले च स्वाहा नमः श्रुत्याय वध्याय च स्वाहा नमः काट्याय च नीत्याय च स्वाहा नमः सूर्याय च रस्याय च स्वाहा नमो नाद्याय च विशुद्धाय च स्वाहा नमः पूज्याय च अट्याय च स्वाहा नमः वृष्याय च वृक्षयाय च स्वाहा नमो मेघ्याय च विद्युत्याय च स्वाहा नमः ईध्याय च रत्याय च स्वाहा नमः वात्याय च रेश्म्याय च स्वाहा नमः वास्तव्याय च वास्तवाय च स्वाहा नमः सोमाय च रुद्राय च स्वाहा नमः ताम्राय च अरुणाय च स्वाहा नमः शङ्गाय च पशुपते च स्वाहा नमः उग्राय च भीमाय च स्वाहा नमः अग्रे वधाय च दूरे वधाय च स्वाहा नमः हन्त्रे च हनीयसे च स्वाहा नमः वृक्षेभ्यो हरिकेभ्यो स्वाहा नमः ताराय स्वाहा नमः शम्भवे च लोहवे च स्वाहा नमः सिंहराय च नेत्राय च स्वाहा नमः शिवाय च शिवदाय च स्वाहा नमः तीर्थ्याय च पूज्याय च स्वाहा नमः पाव्याय च दाभाग्याय च स्वाहा नमः उद्गरणाय च उत्तरणाय च स्वाहा नमः आपाद्याय च दाभाग्याय च स्वाहा नमः शिष्ट्याय च भेद्याय च स्वाहा नमः सिगत्याय च प्रभाग्याय च स्वाहा नमः किरण्याय च प्रलक्षाय च स्वाहा नमः किंचनाय च क्षयाय च स्वाहा नमः कवदिने च वस्ते च स्वाहा नमः गोष्ठ्याय च सुख्याय च स्वाहा नमः तर्क्याय च गेख्याय च स्वाहा नमः काट्याय च कवेशाय च स्वाहा नमः आमृतयाय च वेश्याय च स्वाहा नमः पावं सव्याय च दस्याय च स्वाहा नमः सृष्ट्याय च हत्याय च स्वाहा नमः लोप्याय च वप्याय च स्वाहा नमः भूर्याय च सूर्याय च स्वाहा नमः पन्याय च प्रहत्याय च स्वाहा नमः पगुणमानाय च च स्वाहा नमः आख्यदे च प्रख्यदे च स्वाहा नमः वकिलेभ्यो देवानां हृदयेभ्यः स्वाहा नमः श्रीमहेभ्यो देवानां हृदयेभ्यः स्वाहा नमः चिन्मत्येभ्यो देवानां हृदयेभ्यः स्वाहा नमः आदिर्हतेभ्यो देवानां हृदयेभ्यः स्वाहा नमः आमीभ्यो देवानां हृदयेभ्यः स्वाहा नामयेभ्यस्तुतेर्जन्मरोहिता येषां पुरुषाणां येषां शुभनामा भेर्मा भव
पिञ्जनां स्वाहा यायत्र शिवा तमो शिवा विश्वाः भेषजी शिवा पुष्ट भेषजी यानां जीवसे स्वाहा इमागं भद्राय तथेकवर्तिनी क्षेत्रीराय प्रभरामहे नमो यथा न सुमसद्विपदे कृष्णदे त्वं संग्रामे अस्मिन् नामः स्वाहा मृणानारुद्रातनामयस्कृते क्षेत्रीराय नमसा धीमते यच्छन्तयोश्चन्द्राय चेतास्यामरुद्रप्रणीतौ स्वाहा मानवहान्तमतमानो अर्भकं मानवक्षन्तमतमानवक्षतो मानवध्ये पितरं मोतभातरं प्रियामान् सदमोरुद्रदेश स्वाहा मानस्तोके हेमानाय हेमानो कोढमानो स्वेदवेदः वीरान् मानारुद्रभाटिलामधेर्हस्मिन् गौरनाढेविदे स्वाहा आराते बोधनतुर्भग्ने क्षत्रिराय सुमनस्मे तु रक्षाणमधेरेव मुख्यधारश्चर्मयश्चितिवरः स्वाहा स्तेष्टरङ्गं परिनिवान् मृगन्नभीमवत्पुत्रो रुडाते तस्वानोऽन्यन्ते अस्मिन्वकुण्डसेना स्वाहा परिणोरुद्रस्वहेतिर्प्रणवपरित्वेषश्च जन्मद्रघायोः अवस्थिनामभवद्भ्यस्तनश्वमेभस्तोकाय प्रजानय स्वाहा वीरहट्टमशुभशुभोत्सवनाभवा परमे वृक्षाय धन्यधाय कुन्दनाराज्ञानाय स्वाहा चिकिरदिव्योहितमस्ते स्तुभर्वः यास्ते सहस्रिं हेरयोनिपुण्यपुण्यपुण्य स्वाहा सहस्राणि लोकधावाहवोस्तमहेतयः तासामीशाना भगवत्पराजीनां भागवति स्वाहा सहस्राणि सहस्रशोये रुद्राणि भोग्याः तेषां सहस्रयोधने धन्वान्नसि स्वाहा महद्भिर्भवेन्द्रक्षेपाधि तेषां सहस्रयोधने धन्वान्नसि स्वाहा यत्रीवासरिन्धा सर्वाभाक्षमाकराः तेषां सहस्रयोधने धन्वान्नसि ओम शांति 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 ओम ह्रीं मंगलाहे गंधं सुरद्धा निर्वाहकरंधना मृत्युरुष्यवामना स्वाहा रुद्रो अग्नोयो अप्सियोधेडो रुद्रो शासनाग्नेस्मै रुद्रानमो स्वाहा आदित्यात्मने श्रीरुद्राय नमः ओम दीर्घवेदे चत्वारे ओम कृष्णाविष्णु गुरुदेवा भगवान्गिरः अस्माकमे वर्तयामे गरयश्चमे वत्पराश्चमे सकदाश्चमे वनस्पतिश्चमे हिरण्यश्चमे सीसञ्चमे द्रवश्चमे स्यामञ्चमे लोहञ्चमे अग्निश्चमावश्चमे वीरधश्चमे औषधश्चमे कृष्णवत्यञ्चमे कृष्णवत्यञ्चमे ग्राम्याश्चमे पशुवारण्याश्च यज्ञेन कल्पन्तां वित्तञ्चमे वित्तश्चमे भोगञ्चमे भूतश्चमे वसुतमे वसुतश्चमे कर्मश्चमे शक्तिश्चमे अर्थश्चमे यमश्चमे दश्चमे गतश्चमे स्वाहा ओम अग्निश्चमेन्द्रश्चमे सोमश्चमेन्द्रश्चमे शिवदाचमेन्द्रश्चमे सरस्वतीचमेन्द्रश्चमे पोषाचमेन्द्रश्चमे बृहस्पतिश्चमेन्द्रश्चमे मित्रश्चमेन्द्रश्चमे वरुणश्चमेन्द्रश्चमे त्वष्टाचमेन्द्रश्चमे धाताचमेन्द्रश्चमे विष्णुश्चमेन्द्रश्चमे विष्णुश्चमेन्द्रश्चमे मरुतश्चमेन्द्रश्चमे विश्वेचमे देवा इन्द्रश्चमे पृथिवीचमेन्द्रश्चमे अन्तरिक्षञ्चमेन्द्रश्चमे द्यौश्चमेन्द्रश्चमे दिशश्चमेन्द्रश्चमे मोर्थाचमेन्द्रश्चमे प्रजापतिश्चमेन्द्रश्चमे स्वाहा ओम अगुंसश्चमे रश्वश्चमे धाभ्यश्चमे धिर्दिश्चमे वागुंसश्चमे इन्द्रयामश्चमे ऐन्द्रवायश्चमे मैत्रा वरुणश्चमे प्रस्थानश्चमे शुक्रश्चमे मन्धीचमे आग्नेयश्चमे वैश्वदेवश्चमे ध्रुवश्चमे वैश्वानश्चमे ग्रहाश्चमे ग्राह्याश्चमे इन्द्राग्नश्चमे वैश्वदेवश्चमे मर्तदयाश्चमे माहेन्द्रश्चमे आदित्यश्चमे सावित्रश्चमे सारस्वतश्चमे पौष्णश्चमे वाद्रिवतश्चमे हार्योजनश्चमे स्वाहा ओम यद्भस्मे वदश्चमे वेदश्चमे दृष्टिहाश्चमे सजश्चमे वदाश्चमे ग्रामाश्चमे स्वरवश्चमे वरवाश्चमे दिशावनेश्चमे द्रोणकरश्चमे वाजव्याश्चमे वोदभृश्चमे आधवनीयश्चमाग्नि ईन्धनश्चमे हृद्धारश्चमे ग्रहाश्चमे सदश्चमे तयवश्चमे तयवीचमे दित्यवार्चमे दित्योहेचमे वंजार्चमे वंजावीचमे दिवत्सश्चमे दिवत्साचमे दिव्यवार्चमे दिव्योहेचमे पष्टवार्चमे पष्टौहेचमे मोक्षाचमे वशाचमे रसभश्चमे वेहञ्चमे ढवाञ्चमे धैर्यश्चमायज्ञेन कल्पतां प्राणो यज्ञेन कल्पतां पानो यज्ञेन कल्पतां ज्ञानो यज्ञेन कल्पतां चक्षुर् यज्ञेन कल्पतां दुश्रोत्रं यज्ञेन कल्पतां मनो यज्ञेन कल्पतां वाक् यज्ञेन कल्पतां महात्मा यज्ञेन कल्पतां यज्ञो यज्ञेन कल्पेतां स्वाहा विष्णुभ्यां नमः
ओम अग्निहोत्रात्मने हृदयामि ओम सहस्रजीरुषा पुरुषः सहस्राक्षः सहस्रपात् भूमिं विष्णुतोर्त्वा अत्यतिष्ठदिशां स्वाहा पुरुष एवेदकं सर्वं यद्भूतं यश्च भव्यं उदामृतत्वस्येषाणः दन्येनातिरोहति स्वाहा एतावानस्य महिमादोऽध्यायागश्च पुरुषः पादौ अस्य विष्णाभूतानि त्रिपादस्य अमृतं दिवि स्वाहा त्रिपादौ ऊर्ध्वोदयि पुरुषः पादौ ओस्येह भवात्मनः तदा विष्णुर्विक्रामदो नाशनानशने अभिस्वाहा तस्मात् विराटजायदा विराजोऽधिपुरुषः जातोऽत्यरिष्टा पश्चाद्भूमिधो स्वाहा यत्पुरुषेण हविषा देवा यज्ञपतन्वदा सन्तोऽस्यासीराज्यं ग्रीष्म यद्भशरद्भवि स्वाहा सप्तास्यासन्वर्धयः त्रिसप्तसमितकृताः देवायज्ञन्तन्वानाः बद्धन्पुरुषं वशग्स्वाहा तञ्यज्ञं दर्शे प्रोक्षण्णो पुरुषं जातं कृतः तेन देवायन्दा साध्यार्भयश्चे स्वाहा तस्मात् यज्ञात् सर्वभूतः संभृतं पुरुषदाज्यं शोकस्ताश्चक्रेवाजव्यानो आरण्यां का भूरुपादामुच्येते स्वाहा ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यकृतः ऊरु तदस्य वैश्यः पद्भ्यागं शूद्रो अजायत स्वाहा चन्द्रमांसो जातः चक्षुः सूर्यो जायतां घातेन्द्रश्चाग्निश्च प्राणाद्वायुर्जायत स्वाहा नाभ्या आसीत् अन्तरिक्षं शीर्ष्णोद्यो संवर्तता पद्भ्यां भवृतशस्त्रोत्रा तथा लोकागमकल्पयन् स्वाहा वेदाहमेतं पुरुषं महान्तं आदित्यवनन्तं सस्तवारे सर्वाणि रूपाणि विजित्य धीरः नामानि कृत्वा भेदनिधास्ते स्वाहा धातावरस्ताद्यवदागहारा शक्रः प्रविद्वान् प्रतिशतस्रः तमेवं विद्वान् अमृत इह भवति नान्यः पन्थाजनाय विद्यते स्वाहा यज्ञेन यज्ञवैषा यं वायुस्तत्त्वात्मने धूम्रकृपया नमः स्वाहा तं तेजस्तत्त्वात्मने धूम्रकृपया नमः स्वाहा तं अमृततत्त्वात्मने अमृतोपहाराणि वेदयामि नमः स्वाहा सं सर्वतत्त्वात्मने ताम्बूलान् सर्वोपचारपूजान् परिकल्पयामि नमः स्वाहा हरीणां श्रीरुद्रहोमिन भगवान् सर्वात्मकः ब्रह्म यज्ञेश्वरः सुप्रीणादो यजमानस्य श्रीरुद्रानुग्रहप्रसादसिद्धिरस्तु ओम तदंगा स्वाहा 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 जगदम्बार्पणमस्तु निपदो देव्यो उद्वदाः ज्योतिषावाधते तमाह स्वाहा निरस्वसारमस्कृतोषधं देव्या आझति अपेदूहासते तमाह स्वाहा ओम सानो अद्ययस्य भजन्यतेजामह्नवक्ष्महि वृक्षेण राजतं मया स्वाहा निग्रामा आसो विक्षतनिबध्वन्तो निपक्षिणाः निस्येना निपदो देव्यो उद्वदाः ज्योतिषावाधते तमाह स्वाहा निरस्वसारमस्कृतोषधं देव्या आझति अपेदूहासते तमाह स्वाहा ओम सानो अद्ययस्य भजन्यतेजामह्नवक्ष्महि वृक्षेण राजतं मया स्वाहा निग्रामा आसो विक्षतनिबध्वन्तो निपक्षिणाः निस्येनात्राणदेविके करवल्लव सिंहिनिधरिस्मान् नक्षत्रपदः नेत्रत्रयाय विषडो सर्वस्वरूपे सर्वेशि सर्वशक्तितं विधि भयेभ्यस्त्राहि देवी दुर्गे देवी नमोस्तुते ओम स्त्रायफडो भूर्भवस्वरोदिग्बन्धः ध्यानम् ओम विद्युद्धामसमप्रभां मृगपतिस्कन्धस्थितां नेत्रां भजे लं पृथिवीतत्त्वात्मिकायै चण्डीप्रदेवतायै नमः गन्धं मृगपतियां नमः स्वाहा हम आकाशतत्त्वात्मने विष्णुमृगपतियां नमः स्वाहा यं वायुस्तत्त्वात्मने धूम्रमृगपतियां नमः स्वाहा तं तेजस्तत्त्वात्मने दीपमृगपतियां नमः स्वाहा त्वं अमृततत्त्वात्मने अमृतोपहाराणि वीरयां नमः स्वाहा सं सर्वतत्त्वात्मने चण्डीप्रदेवतायै नमः ताम्बूलादि सर्वोपचारपूजान् कृपयां नमः स्वाहा जगदम्बार्पणमस्तु నేను చూసి చెప్పవచ్చు ఓకే ఇంకొక గిన్నె పట్టండి కొద్దిగా శ్రావణి గిన్నె పట్టండి నెయ్యి
చిన్నవి గిన్నెలన్నీ పోయినాయి నేను జాగ్రత్త చేసి పెట్టుకున్నాను. 5-6 గిన్నెలు పోయినాయి మీడియం గిన్నెలు రూపాయల ప్రకారం చెప్పారు కొద్దిగా రూపాయలు ఇక్కడ స్వాహాకారాలు చెప్పినప్పుడు మారిపోద్ది. స్వాహాకారం చెప్పినప్పుడు వ్యాకరణానికి అనుగుణంగా వస్తుంది. అందులో నెయ్యి వేసేసుకున్నాను. రెండు ఉన్నాయి, ఇది ఉన్నాయి కదా వేస్తారా? ఇందులో వేయాలా? దేనికి కరుగుతుందనే అందులో వేసేసుకుని అవిస్తే అందులో వేసేసుకొని ఇది వేసుకోవాలి. అది కాదు సంస్కారం చేసింది కదా, ఇది వేసుకుంటే తర్వాత ఇదిగో అవన్నీ ఏవి పెట్టండి తిరుపతికి. అరటిపళ్ళు అక్కడ ఉన్నాయి నాన్న, అరటిపళ్ళు కూడా పెట్టాలి. అవిస్తే కొద్ది తగ్గించే వేస్తాను. 3 తక్కువ ఉన్నాయి. సరే కానీ ఓం మార్కండేయ ఉవాచ స్వాహా. ఓం సావర్ణి సూర్యతనయో యోమన కథ్యదేష్టమః నిశావేద తద్బుద్ధిం విస్తరాద్ గదదమః స్వాహా. ఓం మహామాయాన భావేన యథా మన్వంతరాధిపః సబహూవ భాగస్సావర్ణిస్తనయోరవే స్వాహా. స్వారోచషేం తరే పూర్వం చైత్రవంశసముద్భవः సురధో నామ రాజా భూత్ సమస్తే క్షితిమండలే స్వాహా. తస్య బాలయ తస్యమ్యః ప్రజా పుత్రాణి వవృధాన్ ఉభోశ్చత్రవో భోవా కోలా విధ్వంసినస్తదా స్వాహా. తస్య ధైర్యమది ప్రవృదండినः న్యూనైర్విశతైర్యుద్ధే కోలా విధ్వంసిభ్యర్జిత స్వాహా. తతస్వపురమాజాతో నిజ దేశాదివో భవదో ఆక్రాంతస్తమాభాగస్తైస్తదా ప్రబలారభిः స్వాహా. అమాత్యైర్బలవృద్ధష్టైర్దుర్బలस्य దురాత్మభిः కోశవరం చాపహృతం తత్రావిష్టవ్రేతత స్వాహా. మృగయాం వ్యాజేన హృతస్వామ్యశ్చ భూపతిः ఏకాకే హయమారుహ్య జగామ గహనం వనం స్వాహా. సదద్రాశ్రమద్రాక్షి దుర్ధైర్ధన్మతః పాల్యదేన వా జానే స ప్రధానో మే శూరహస్తి సదామద స్వాహా. మమ వైరశయ్యాతః కాన్ భోగాన్ ఉపపృచ్ఛతే ఏమ మానదానిత్యం ప్రసాదతన భోజనై స్వాహా. అనువృత్తింధ్రోద్యేద్య కుర్వంత్యన్యమహీభృతాం అసమ్యగ్వే శీలైస్తైః కర్వద్భిः సతతం వ్యయం స్వాహా. సంచతస్సోతి దుఃఖేన క్షయం కోశోగమిష్యతి ఏతచ్చారణ్యశ్చ సతతం చింతయామాసపార్థివ స్వాహా. తత్ర విప్రాశ్రమాభ్యాసే వైశ్యమేకం దర్శసః సపృష్టస్త్వేన కస్త్వం భో హేతుశ్చాగమనేత్ర స్వాహా. సశోకైవ కస్మాత్మం ధర్మణా యవలక్ష్యసి ఇత్యాకర్ణ్యవచస్తస్య భూపతే ప్రణయోదితం స్వాహా. మృత్యువాచదం వైశ్య ప్రశ్రయామృతమృపం స్వాహా. వైశ్యమువాచ స్వాహా. సమాధిన్నామ వైశ్యోహముత్పన్నో ధరణాంకులే స్వాహా. పుత్రదారైర్దస్తశ్చ దృఢోభాదశాతభిः విహీనశ్చ ధనైర్ధారైः పుత్రైరాదాయ మే ధనం స్వాహా. మనోభ్యాగతో దుఃఖైర్దస్తశ్చాప్తబంధభిः సోహన్నవేది పుత్రాణాం కుశలాకుశలాత్మికాం స్వాహా. ప్రవృత్తింశుజనానాం చ జారాణాం చాత్ర సంస్థితः కిన్ని తేషాం గృహే క్షయం అక్షయం కిన్న సాంప్రతం స్వాహా. కథంతే కిన్న సద్వృత్తా ధర్వృత్తా కిన్న మే సదా స్వాహా. రాజోవాచ స్వాహా. ఏన్నస్తో భవారబ్ధై పుత్రదారాదిభిర్దినై స్వాహా. తేషు కిం భవత స్నేహం అన్వధ్నాదిమానసం స్వాహా. వైశ్యమువాచ స్వాహా. ఏమేతత్యథా ప్రాహ భవానస్ం గతం వచ స్వాహా. కింకరవధ్నాది మమ నిష్ఠృతామరః యైః సంత్యజ్య తృష్ణేహం ద్రవబ్ధైరాగత స్వాహా. ప్రతిసృజన హార్దిం చ హార్దితే స్వమే మనః కిమేతన్నాభిజానామి జాననపి మహావతే స్వాహా. యత్ ప్రేమ ప్రవణం చిత్తం విఘ్నేష్వపిబంధుజో తేషాం కృతేమ నిశ్వాసో ధర్మణస్య జ్ఞాయతే స్వాహా. కరోమి కిం యన్న మనస్తే
विश्वप्रीतिश्रेष्ठं स्वाहा मार्कण्डेयवाच स्वाहा ततस्तौ सहितविकृतं मुनिं समुपस्थितौ स्वाहा समाधिन्नाम वैश्योऽसौ सतिपार्थवसत्तमः कृत्वा ततो धान्याय यदार्हं तेन संविदं स्वाहा वो विष्णुकथाकाश्च कृतवैश्वार्धिवौ स्वाहा राजोवाच स्वाहा भगवन् स्वामहं पृष्ठमिष्टाङ्गे स्वखिलेश्व विश्वाहा जानतो विधाग्यश्रीमेतन्मुनिसत्तमा अयञ्जनकृतपुत्रे धारयेण भृत्यैस्तधौञ्जध स्वाहा स्वजनेन सृजन्तिक्तस्तेषहार्धि तदाप्यति एवमेष तदाहं च त्वावत्यन्तदुःखितौ स्वाहा दृष्टदोषे विषयमत्वा कृष्टमानसौ मानसौ तद्गिमेतन्महाभागयन्मोह ज्ञानोरविस्वाहा उमास्य भवत्येष विवेकान्धश्च मूढता स्वाहा ऋषिर्वाच स्वाहा ज्ञानमस्ति समस्तस्य जन्तोर्विषयगोचरे स्वाहा विशेषश्च महाभाग याति जीवं पृथक् पृथगो दिवान्धाः प्राणः केचित् रात्रान्धास्तधावरे स्वाहा केचित् दिवा तथा रात्रौ प्राणस्तुल्यदृश्यः ज्ञानमजासत्यं किन्तु न हि केवलं स्वाहा यतो हि ज्ञानं सर्वे पशुपक्षिमृगादयः ज्ञानं च तन्मनुष्याणां यत्तेषां मृगपक्षिणां स्वाहा मनुष्याणां यत्तेषां तुल्यमन्यत्तदोभयोः ज्ञाने विशदपश्चैतान् पतङ्गान् चापतञ्च स्वाहा कणमोक्षात् दान्मोहात् वीड्यमानानपक्षधा मानुषां रजव्याघ्रा साभिलासा तदां प्रति स्वाहा लोभात् प्रत्यप्रकाराय नन्वेदान् किं न पश्यति तथा विमुदावर्ते मोहकर्ते निपातिता स्वाहा महामायां प्रभावेन संसारस्थितिकारिणा तन्नात्रविष्णुमिकार्य योगनिद्राजगत्पते स्वाहा महामाया हरश्चैषा तया सम्मोक्ष्यते जगतो ज्ञाननामपि चेतां च देवी भगवती हि सा स्वाहा पुरादाकृश्च मोहाय महामायां प्रयच्छति तया विसर्जते विष्णुं जगते तच्चराचरं स्वाहा तैषां प्रसन्नावृतानुणां भवति मुक्तैः सा विद्या संहारकारिणीं स्वाहा निद्रां भगवती विष्णुरद्रां तेजसप्रभो स्वाहा ओम ब्रह्मवाच स्वाहा ओम पुं स्वाहा त्वं सुधा त्वं हि विषड्गारसुरात्मिका स्वाहा सुधा त्वं क्षयनित्ये त्रिधामात्रात्मिका स्थिता अर्धमात्रास्थिता नित्या यानचार्या विशेष स्वाहा त्वमेव सन्ध्या सावित्री त्वं देवी चरणीव्रा त्वयि तद्धारि देवी विश्वं त्वयि तत्सृजिते जगत् स्वाहा त्वयि तत्पालिते देवी त्वं चिन्ते सर्वदा विसृष्टौ सृष्टिरूपात्मं स्तुतिरूपाचपालने स्वाहा तथा संहृतरूपान्ते जगदोऽस्यन्मयी महाविद्या महामाया महामेधा महास्मृति स्वाहा महामोहा च भवती महादेवी महाश्री प्रभृतिस्तञ्च सर्वस्य गुणत्रय विभावनी स्वाहा कालरात्रि महारात्रि मोहरात्रिश्च दारुणा त्वं श्री त्वमीश्वरी त्वं हरिस्त्वं बुद्धिर्बोधलक्षणा स्वाहा लज्जावष्टिस्तदावष्टिस्त्वं शां संहारकारिणीं स्वाहा निद्रां भगवती विष्णुरद्रां तेजसप्रभो स्वाहा ओम ब्रह्मवाच स्वाहा ओम पुं स्वाहा त्वं सुधा त्वं हि विषड्गारसुरात्मिका स्वाहा सुधा त्वं क्षयनित्ये त्रिधामात्रात्मिका स्थिता अर्धमात्रास्थिता नित्या यानचार्या विशेष स्वाहा त्वमेव सन्ध्या सावित्री त्वं देवी चरणीव्रा त्वयि तद्धारि देवी विश्वं त्वयि तत्सृजिते जगत् स्वाहा त्वयि तत्पालिते देवी त्वं चिन्ते सर्वदा विसृष्टौ सृष्टिरूपात्मं स्तुतिरूपाचपालने स्वाहा तथा संहृतरूपान्ते जगदोऽस्यन्मयी महाविद्या महामाया महामेधा महास्मृति स्वाहा महामोहा च भवती महादेवी महाश्री प्रभृतिस्तञ्च सर्वस्य गुणत्रय विभावनी स्वाहा कालरात्रि महारात्रि मोहरात्रिश्च दारुणा त्वं श्री त्वमीश्वरी त्वं हरिस्त्वं बुद्धिर्बोधलक्षणा स्वाहा लज्जावष्टिस्तदावष्टिस्त्वं शां लक्ष्मीप्रीत्यर्थी मध्यमचरित्रजपी विनियोग मध्यमचरित्रहवने विनियोगः स्वाहा युद्धनिशम्य देवानां जां समतसूदनः विकारकं जम्भुश्च भ्रूडि विडलान्नौ स्वाहा तदधिगपूर्णशक्नोदनातः निश्चक्रामं हत्ये च ब्रह्मणस्यङ्कृतस्य स्वाहा अन्येषां चैव देवानां चक्रादीनां चैतः निर्गतं समहत्ये च सच्छैकं समगच्छत स्वाहा अतीव तेजकोटं ज्वलन्तमेव प्रवदनं ऋतुस्तेजुरास्तज्वालां व्याप्तिकन्त्रं स्वाहा अतरं तत्र तेजः सर्वदैव शरीरम् एकस्थन्दतः भवनारि व्याप्तलोकत्रयेन्द्रभिः स्वाहा यदभूत्यां भवत्तेजस्तेन जायते तन्मुखं यामेन जा भुन्केशा बाहो विष्णुतेजः स्वाहा सौम्येन स्तनयोरिग्धं मध्यं चैन्द्रेणा भवतो वारणे लिङ्गोलितं तेजा भव स्वाहा ददासुभृङ्गेयुरान् सर्ववासु नूपुरो तद्वद्ग्रयैवेकं त्वं स्वाहा अङ्गुलीयकरत्नानि समस्ताः स्वङ्गुलीषजा विश्वकर्मादोदश्च वर्षं चादिन्मलं स्वाहा अस्त्राण्यनेकरूपाणि तदा भेद्यं दंशनो अम्लानिमङ्गलां मालां शिरस्य रजजाप्रां स्वाहा
अधज्जलहस्तश्री पंकजं चादशोभनं हिमवान् वाहनं सिंहं रत्नानि विधान स्वाहा दावशून्यं श्रियापानवात्रं धनाधिपः श्रेष्ठसर्वनागेश महामणिविभूषणं स्वाहा नागाहारं ददस्ये धत्ते यः पृथिवीमिमाम् अन्यैर्विचदैर्देवी भूषणैरायुधैस्तथा स्वाहा सम्मानदानादोच्चैः साटः सम्मुहुर्मुहुः तस्यानादेन घोरेण कृष्णमा पूरतर्णभः स्वाहा उमायादि महदा प्रतिब्धमहानुभूतो चक्षुपुस्तकलालोका समुद्राश्चिम्बिरे स्वाहा सुजालोसदाश्चैलस्तकलाश्रमिः धराः जयदेवाश्रमदा तामोच सिंहवाहिनीं स्वाहा तुष्टरुणयश्चीनां भक्तिनं रात्ममूर्तयः दृष्ट्वा समस्तं संक्षुब्धं त्रैलोक्यमुरारय स्वाहा सन्नद्धाखिलसैन्यास्ते समस्तस्तुरुदायुधाः आकिविदक्रोधदाभाश्रमिहिषासुर स्वाहा अभ्यदातं शुद्धमशेषैर्वशैर्वृतः सददर्शदोदेवीं व्याप्तलोकत्रयन्तत्रयान्दुषा स्वाहा पादाक्रान्त्यानद्भं किरीटोलिखिताम्बरां शोभिदाशेष बादारां धनुजानस्नेतां स्वाहा द्विशोभजहस्त्रेण सन्तात् व्यापिनं स्थिता ततप्रवृत्तयुद्धं दया देव्यासृतभ्यां स्वाहा शस्त्रास्त्रयोधामुक्तिरादे विदगन्धर्म महिषासुरजैनानि चक्षुराख्यो महासुर स्वाहा विदेजामश्चान्ये चतुर्निकुलान्वितः रथानविदेशभ्यो महासुर स्वाहा अयुध्यदायदानां सहस्रेण महाहरोः पंचाशद्भिश्च नीतैरसुरो महासुर स्वाहा ऐदानां चतुर्भिर्भास्कुलो युधैरणे गजवासहस्रौखैरणिकै परिवारतः स्वाहा रुदरथानं कोट्याचिध्ये तस्मिन् युध्यदा विडालाख्ययुधानां च पंचाशद्भिर्दायथैः स्वाहा युधे समीये तत्र रथानां परिवारतः अन्ये च तत्र युधशो रथनागहैर्वृतः स्वाहा युधसमीये देव्याः सह तत्र महासुराः कोटिकोटिसहस्रेषु रथानां तन्द्रां तथा स्वाहा हयानां च युद्धे तत्राभून् महिषासुरः तोमरैर्भिन्दबालश्च व्यक्तिभ्रंसरैस्तथा स्वाहा युधसमीये देव्याः देवी महादेवी द्वितीयः नमो देवी महादेवी शिवाजी सुन्दरः नमोकृति भद्राजी क्रीडा दुर्गे हरदुर्गे सत्यात्म श्रीमानसिकामाः ओम नमश्चिन्तिकाजे ओम नमश्चिन्तिकाजे ओम श्रीं वृषभवाच स्वाहा धन्यवाद तपसीनि भगवती महाग्रह येनानि चक्षुरोपापितो योद्धुदां स्वाहा देवीं सर्वगुणेन वक्रधरेश्वरः उठानिर्देशनं प्रभुकृष्णेन स्वाहा तस्य चित्वाद देवी देवी विजयमुद्रा विरामरयां वाणि यन्दां जिन्वारां स्वाहा इच्छेन तदधनसुद्यो भजं छादिसंस्कृतो भजं चादिसंस्कृतं विद्यावती रात्रि जन्मधनामादि स्वाहा उत्थितधनागधरास्वदगार्दिकी अभ्यदां देवीं खड्गधर्मो स्वाहा सिंहवाहक खड्गेन दक्षिणधारणमूर्धनि आदिघातदेवी देवी भक्तिदेवी स्वाहा तस्याखड्गोप्राप्ति भुवानवन्दना उददिव्याहदवन्दको स्वाहा शिक्षे भद्रगाल्या महात्मा याज्ञमानं तेजोभेदं स्वाहा दृष्टार्था दक्षुरं देवी शूरं सदा दक्षुरं तथा तेन एकं ब्रह्मः स्वाहा तेजस्म हारि महे जजमोदो आदिगाम जावष्टाम सदान स्वाहा सूर्यज्ञ मोदन देव्या सर्वजातनो गंगाराज रामो पादया मानसप्रभा स्वाहा भगवान श्रीराम दृष्टा कदमविदः शिक्षेव्या दक्षुरं बाली सर्वजातन स्वाहा तस्मै सुखिरसंहारि सदा बाहुध्येन ओम बाहुध्ये विधेन चित्रकार स्वाहा जमावत्तुस्मा नागा महेंद्रो विभाते सर्वभ्य प्रहारे हृदय स्वाहा दो वेगात्म सुत्य चित्रकारा कलहार चाव सुब्रह्मण्य स्वाहा दग्रस्य नैवेद्या कला शालिग्रहदा तंतुक्ति दर्शेला श्रीवाद स्वाहा देवी प्रधा रामाने चुने वाग्ने गदम मात्रं हि वागवानि ताम्रं ध्यानं स्वाहा
देवी स्मृति समृद्धि स्वाहा श्रीकोशाद्यत्यस्या पार्वत्या निश्चिताम्बिका कौशिकी समस्ते स्वाहा तस्यां कृष्णाभूत स्वामी पार्वती कालिकी समाख्याता हिमाचलश्रया स्वाहा तदम्बिका विभ्राणां समरोहरं तदुण्डश्च मृत्युशंभयो स्वाहा आभ्यां भयजाख्याता अतीव समरोहरा काव्यास्ते श्री महाराज भाजन्ति हिमाचलं स्वाहा नैवतात्रकद्रुवं दुष्टं केन सत्तमं न्यायदाङ्गाभ्योदेवी गृह्यदां चासरेश्वर स्वाहा श्रीद्रुमतिजारोङ्ग्ये द्योतयन्ति दिशस्पृशा साधुदच्छुजेन्द्रदाम्भवान् दर्शमर्हति स्वाहा यानरत्नानि मनयोगजास्वानि दिनवे प्रभो त्रैलोक्यं समस्तानि साम्प्रतं भासते गृहे स्वाहा ऐरावतस्मानितो रत्नपुरन्दरात् पारजातदर्शायन् दधेच्छेश्रवाय स्वाहा विमान हंस संयुक्त वेदे गणे रत्रभूत विहानित वेदासीत् वेदसोद्भुतं स्वाहा निधिरेश महाब्द समाहा अधः जलधिस्तस्य व्यङ्गजं चादशोभनो हिमवान् वाहनं सिंहं रत्राणि विधान स्वाहा ओम रत्रभूत विहानित वेदासीत् वेदसोद्भुतं स्वाहा निधेश महाब्दस्मानित धनेश्वराद् किञ्जलिदोषाब्धिर्माला मम्बलान्मुखयां स्वाहा छत्रं देवारणगेः काञ्चनस्रावतिष्ठति तथायंस्य धर्मरजप्रासीत् प्रजापते स्वाहा मृत्युर्कान्तदानां शक्तिरेषत्वया हृता पाशस्तरराजश्च भ्रातस्तवगृहे स्वाहा निशुम्भस्यात् जाता संस्था रत्नजातयः वन्यश्चापि तदोभ्यमग्निसौषधवासी स्वाहा एवं दैत्यं रत्राणि संस्थान् याहुदान्ति श्रीनेत्रवेशा कल्याणि त्वया कस्मान् कृत्यते स्वाहा विशिरवाच स्वाहा निशम्येते विशुम्भस्तदा चण्डमुण्डयोः प्रेषयामः सुग्रीवं दूतं देव्या महासर स्वाहा इति चेति तृप्तर्या सागत्वा वचनान् मम तथा चाप्येति सम्भृत्या तथा कार्यं त्वया लघु स्वाहा तत्र गत्वा यत्रास्ते शैलोद्देशे दिशोभने सादीविन्तां ततः प्राहस्लक्ष्मं मधुरया गिरा स्वाहा दूतवाच स्वाहा देवी दैत्येश्वर शुम्भस्त्रैलोक्ये परमेश्वरः दूतोऽहं प्रेषणस्तेन तत्सकाशमिहागत स्वाहा अव्याहताज्ञः सर्वांसु यशदा देवयोनुषो निर्जदाघ्रदैत्यादि सह यदा सहस्रमस्व स्वाहा मम त्रैलोक्यमखिलं मम देवांशानकाः यज्ञभागानहं सर्वान् वाष्टान् पृथक् पृथक् स्वाहा त्रैलोक्यवरत्राणिकमस्यान्यशेषतः तथैव गजरत्नं च हृत्वा देवेन्द्रवाहनं स्वाहा क्षीरोदमोद्भूतमश्रुरत्नमावरैः उच्चैः श्रवणसंज्ञं तत्प्रतिपत्ति समर्पितं स्वाहा यां जान्यानि देवेश गन्धर्वे सूर्येशारत्नं भूतानि तानि वैयवसोभने स्वाहा स्त्रीत्रभूतान् वान्देवी लोके मन्यामहे वयो सात्मस्तु वागच्छ यद्रत्नभुजो स्वाहा मां वामजम्बामि निशुम्भमुरुविक्रमो भयत्वं रावाङ्गिरत्नभूतादिवय्यत स्वाहा परमेश्वरी उत्रं प्राप्स्यते मत्परिग्रहात् एतद् बुद्ध्यात्मारोच्य मत्परिग्रहामृत स्वाहा ऋषिर्वाच स्वाहा इत्युक्त्वादान्ततो देवीं गम्भीरान्तस्मितादिगो दुर्गा भगवती भद्रा इदं धारिते जगत् स्वाहा देव्यवाच स्वाहा सत्यमुक्तं त्वयानात्र विद्या किञ्चित् त्वयोदितं त्रैलोक्याधिशुम्भस्य निशुम्भश्चाविदतादृश स्वाहा किं त्वत्रेत् प्रतिज्ञातं विद्या तत्क्रियते कथो श्रूयतामल्पबुद्धित्वा प्रतिज्ञायागता वरा स्वाहा यो मां चेति सङ्ग्रामे यो मे दर्पं व्यवोहति यो मे प्रतिपरालोके परेलोके समय भर्ता भविष्यति स्वाहा तथा गच्छ सम्भोत्र निशुम्भावा महात्रः वाञ्छित्वा किञ्चिरेणात्र वाणिं गृह्णात् मे लघु स्वाहा
दूतमुवाच स्वाहा अवलिप्ता च मयिवं त्वं देवी ब्रूहिमा कृतः त्रिलोकेकप्रमादश्च दग्रीशम्भृशम्भयो स्वाहा निशामविद विद्यानां सर्वे देवानवयुधि तिष्ठन्मुखे देवी किं पुनः त्रैत्वमेका स्वाहा इन्द्राद्या सकला देवता तत्स्थलीय शानसंयुगे शम्भादिनां ग्रन्थेषा स्त्रीप्रिया स्थितमुखं स्वाहा सात्वं गच्छ मयिवोक्ता पार्श्वं నీళ్ళు లేకుండా తీసేసి పెట్టేసింది ఓం సాంగాయే సపరివారాయే సవాహనాయే సంస్థితా శంఖచక్రదాచార్య ఖడ్గహస్తాభివాయో స్వాహ యజ్ఞవారాహరం రోమియా బిభ్రతో హరి శక్తిసాప్య యదత్ర వారాహిం జన్య బిభ్రతింతనం స్వాహ నారసింహి బిభ్రతి చతుర్సముఖ ప్రాప్తయా స్వయం ఒరే వాడమ్మ నేను ఎందుకు ఫోన్ చేసినారు రే ఒరే దేవం చచ్చుకు నేను ఫోన్ చేయలేరా ఓ నేను హైదరాబాద్ కాణిపాకానికి ఫోన్ చేసుకొని దేవి చూడశక్తి ప్రస్తుతాన్ చిచ్చేదయాధ్మాత ధనుక్తి మహేష్ భిస్వాహాకృతస్థాకాళీ సూరపాదవిదారదాన్ ఖట్వాంగోదాశ్చారీ ఆ గ్రూప్ లో దాదాపు నా ఫ్రెండ్స్ 5 మంది ఉన్నారు అమ్మాయిలు ఎవరిని గెలగల అసలు నేను రే దానికి ఎందుకు ఫోన్ చేస్తున్నారా నేను రే కొంపతీసి అది ఇక్కడ ఏమని చేస్తాడేమ్రా కాదురా నీకేమన్నా సతీష్ గారు ఏమన్నా ఫోన్ చేస్తాడా ఏంది ఖడ్గం చిచ్చేదిగా ధనుముక్తి శరీర్బాణైశ్చర్మసార్గ్రావణం స్వాహా హతాస్పుస్సదాదిత్యశ్చిన్న ధన్వాంసారథిః జగ్రాహముద్గ్రం ఘోరం విజ్ఞానధనేత్యద స్వాహా చిచ్చేదావతత్యస్య ఉగ్రం జగదీశ్వరైః ధాతోభ్యదావతమష్టిమద్యమేవేగవాన్ స్వాహా సమష్టింపాదయామాస హృదయదజ్యమంగవః దేవ్యా తాం చ సాదేవీ తరేణస్యదా యత్స్వాహా తలప్రహారభృతనిర్వాతమహీతరి దిజ్జనాద సహజాపృత స్వాహా उत्पत्ति प्रभोचे देवी गगनमास्थितः रुद्राभराधाविधे देवजनिका स्वाहा निधंगे दैत्याश्चंडिका प्रस्फुरव शिखरं प्रथम सिद्धं विश्वेकार स्वाहा ध्वनि धुंज
ऋतुजनं ऋतुवेदः कृत्वाः दुर्गादेवी विख्यातं धर्मे नाम भविष्यति नश्चामिदाभिमुखं कृत्वा हेमादे स्वाहा रक्षामि भक्षयिष्यामि मृणां त्राणकामाद दामुने सर्वें स्तोष्यद्या नमोते स्वाहा भीमादेवी विख्यातं धर्मे नाम भविष्यति इदारणाकस्त्रविके महावाधाङ्करस्य स्वाहा दाहं भ्रामरूपं कृत्वा सङ्खेषद्वदो त्रैलोक्यस्य दर्धाय वदस्य महासनं स्वाहा भ्रामरीति मामलोकस्तदास्तोष्यन्ति सर्वतः इत्थं यदा यदावादा दानवोत्था भविष्यति स्वाहा तदा तदा तेर्याहं करिष्यामि संशयं स्वाहा नमो देव्यै महादेव्यै नमो देवी महादेवी शिवाजी सततं नमः नमो प्रकृति भद्रायै लीला प्रदा सदा सांगायै सर्ववारायै सवाहनायै सायुधायै शक्तिगायै ओम सर्वनारायणी देवी एकादशाध्याय देवतायै ओम सर्वनारायणी देवी पूगी भ्रागविदवद्विदुर्गङ्गमाक्षरस्वेर्भजितं सकृतमिमो दारुवीभं महाहरिं होष्यामः स्वाहा जय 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 बोल माता महाराज्ञी की जय हर नमः पार्वती पतये हर हर महादेव ओम नमस्ते वर्षेदापन स्वाहा प्रतिष्ठा गद्धाद्री प्रत्यक्ष प्राहचंडिका स्वाहा ओम देव्यवाच स्वाहा यत्प्रार्थित्वया भवत्वया च प्रणन्दना मत्तत्प्रापिदां सर्वं प्रतिष्ठादा तत्स्वाहा मार्कण्डेय उवाच स्वाहा तदोप्रीर्भोराज्यमिभ्रं शनिजन्मणि अत्रैव च जन्मराज्यम् अथ चतुर्मोपरात् स्वाहा सोऽपि विश्यस्ततो ज्ञानम् अप्रे निर्विन्नमानसः ममत्येहमिति प्राज्ञः सङ्गविच्छिदिकाकं स्वाहा देव्युवाच स्वाहा स्वल्पैरहो विनृपते सुम्राज्यं प्राप्स्यते भवान् स्वाहा हत्वा युगोरस्खलितं तव तत्र भविष्यति स्वाहा मृतश्च भूयः सम्प्राप्य जन्मदेवाप्यवस्वतः स्वाहा सावर्णिको नाम भवान् भवि भविष्यति स्वाहा वैश्चवर्यत्वयायश्च भस्मत्वभिवाञ्छितो स्वाहा सम्प्रेच्छा संसिद्धि तव ज्ञानं भविष्यति स्वाहा मार्कण्डेय भवाच स्वाहा नमाक्षरी ओम चंडी नमाक्षरी नमः गंधम प्रभुयाम स्वाहा मातायत्वात्म प्रभुयाम स्वाहा आयं वास्तवात्म प्रभुयाम स्वाहा आरं तेजस्तत्वात्म प्रभुयाम स्वाहा वम अमृतत्वात्मनि अमृतो भारान् निवेदयामि नमः स्वाहा तं सर्वतत्वात्मनि ताम्बूलादि सर्वोपचारोपचारान् प्रभुयाम नमः स्वाहा ओम अहं रुद्रेभिर्वसुभिश्राम्यहमाद्ये ऋतुविश्वदैवैः अहं मित्राप्रो नाभाभिवर्महिमिन्द्राग्नि स्वाहा अहं राष्ट्री संगमानि वसूनां चिकितुषी प्रथमा जिज्ञानां ताम्मा देवाव्याधृतः पुरत्रा भूरिस्थात्रां भूर्या आवेशयन्तीं स्वाहा मया सोन्नामतयो विपस्यात् यः प्राणीतयीं शृणोत्सिक्त्वा अमन्तभवमान्तवक्ष्यन्ति श्रद्धिश्रुतश्रद्धिवन्ति वदामि स्वाहा अहमेव स्वयमिदं वादामि दुष्टं देवीभिरुतमानुषेभिः यं कामयेदन्तामग्रं कृणामिदं ब्रह्माणं प्रभूषन्तं सुमेधां स्वाहा अहं रुद्राय धनदातानां ब्रह्मद्विषेतरावेहं तवावो अहं जनाय समदं कृणाम्यहं द्यावा पृथिवी आविवेश स्वाहा अहं सुविपितरामस्य मूर्धन् मम योनिरप्स्वा अन्तस्ता भद्रे तदा विदिष्टे भुवनानि विश्वदामौन्द्यामर्षणो सृजामि स्वाहा अहमेव वाताय प्रवाम्यारभामाना भुवानानि विश्वा परो दिवा पर एनापूर्थिव्येदावादि महिना सम्बाभूव स्वाहा जगदम्बार्पणमस्तु सौम्यायां ध्यानम् ॐ या देवी मधुपीठप्रशमणी या माहिषोर्मूलिनी या धूम्री क्षजण्डमण्डलमणी या रक्तबीजासनी या शम्भादिशम्भविचितमणी या सिद्धलक्ष्मी परा सा चण्डी नवकोटिसिद्धिदा मां पाद विश्वेश्वरीं पृथ्वीतत्त्वाग्नि चण्डीप्रतिपदायै महागन्धं मृगुण्यां नमः स्वाहा माकाशतत्त्वाग्नि मृगुण्यां नमः स्वाहा यं वायुतत्त्वाग्नि मृगुण्यां नमः स्वाहा तं तेजस्तत्त्वाग्नि मृगुण्यां नमः स्वाहा तं अमृततत्त्वाग्नि अमृतोपहाराणि वीर्यां नमः स्वाहा तं सर्वतत्त्वाग्नि चण्डीप्रतिपदायै नमः ताम्बूलादि सर्वोपचारोपचारान् मृगुण्यां नमः स्वाहा ओम भू स्वाहा अग्निधन मम ओम भव स्वाहा वायुधन मम भव स्वाहा सूर्याय मम भूर्भुवस्व स्वाहा प्रजापतिधन मम हरेण मया संकल्पिता
అన్నం కూడా అక్షతలు ఇక్కడ కొంచెం వెళ్ళిపోయి అక్షతలు మీరు అనేన మయా సంకల్పిత దేవీ శరణవరాత్రి పర్వదినాంతర్గత ప్రథమ దివస సాయంకాల ప్రదోషమయే శ్రీరుద్ర సహిత చండీ హవనేన భగవాన్ సర్వాత్మిక సర్వం శ్రీ పరమేశ్వర విఘ్నేశ్వరార్పణమస్తు. విఘ్నేశ్వరస్సు ప్రీణాతు వ్రతం సుకృతమస్తు. అదితేన్వ ముగ్గుస్థాః అనుమతేన్వ ముగ్గుస్థాః ప్రస్తదేన్వ ముగ్గుస్థాః దేవసవిద ప్రాసావీః. आज पूर्ण ओम विष्णु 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 ओम ओम होम सांगफल सिद्ध्यर्थो आज पूर्णाहुति होशी. ओम सप्तदे अग्ने समिध सप्तजिह्वा सप्तरथय सप्तधाम प्रियाणि सप्तहोत्रा सप्तधात्वा यजन्ति सप्तयो निरावण स्वाघृतेन स्वाहा. अग्ने सप्तहोत्रेदं नमः. ओम पूर्णाहुतिमुत्तमां जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति तथोऽयं वै पूर्णाहुतिः. अथोऽयं वै पूर्णाहुतिः अस्यामेव प्रतिष्ठति. स्वाहा. जय बोल विघ्नेश्वर भगवान की जय. ओम भो स्वाहा. अग्निर्नमः भव स्वाहा. वायुर्नमः भव स्वाहा. सूर्यार्नमः भूर्भुवः स्वाहा. प्रजापतिर्नमः देवेन मुखस्थाः अनुमतेन मुखस्थाः सरस्वतेन मुखस्थाः देवसविदप्रासावीः. अनेन संकल्पित प्रथम देवी शरणवरात्रि प्रथमदिना सायंकाल श्री चंडी हवैर भगवान सर्वात्मिका सर्वं श्री विघ्नेश्वरस्य प्रीणातु परमेश्वरार्पणमस्तु. सब गिल्ली मन नैवेद्यम అక్కడ వచ్చేసి మండలంలో చేసి బద్దపండు ఎన్ని ఉన్నాయి ఎన్ని సీసర్లు ఉన్నాయి ఒకటే